ॐ अथ श्री श्रीश्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवेमुपौहयेशेर्मा देवेर्जुषतां कां सोऽस्मितां हिरण्य प्राकारमार्द्रां ज्वलन्ते तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपह्वयेश्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ते चन्द्रां प्रभासां यशसा ज्वलन्ते श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मेर्मे नश्यतां त्वां वृणे आदित्यवर्णेतपसोधिजातो वनस्पतिस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखकीर्तिश्च मणिना सः दुर्भूतोऽस्मि राष्ट्रेऽस्मिन् क्रि कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहाद् गन्धद्वारां दुराधर्षां नित्य पुष्टां करेषिणेम् ईश्वरेगं सर्वभूतानां तामिहोपौहयेश्रियं मनसः काममाकूतिं वाजः सत्यमसे पशूनां रूपमन्नस्य मयिश्रेश्रयतां यशः कर्दमेन प्रजा भूतामयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रुजन्तु स्निग्धा चिक्ले तव गृहे निच देवें मातरघुं श्रियं वासय मे कुले आर्धां पुष्करिणीं पुष्टिं सुवर्णा आं हे ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महा आर्धां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मलये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसत गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभ श्रीमन्मन्दकटाक्षलब्ध वभवद्ब्रह्मेन्द्रगङ्गाधराम् ं त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीश्च श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौपाशमभीतिमुद्रां करैर्वहं ते कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्येत्र्यम्बिके देवी नारायणि नमोऽस्तु ते ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिशान्तिशान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ